श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः। ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने
हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः
ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने
हम सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गों लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः
हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः
श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं
हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट्
हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः
श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने
हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हंसं फट् हंसः
श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने
सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं हं हां गोरक्षनाथाय निरञ्जनात्मने हं सं फट् हंसः ॐ श्रीं गौं लीं